ॐ श्रौत्रार्हन्ति चणैरोण्यैर्महर्षिभिरहर्तिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे ऊनविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् ऊनविंशे पाठे सर्वादौ सत्यापपाशरूपवीणा इत्यत्र वर्णशब्दः यः पठितः ततः ण्यन्तस्य वर्णी इति धातोः नामधातोः रूपाणि अवशिष्टानि लुटः आरभ्य लृङ्लकारं यावत् वयं सर्वाणि अपि रूपाणि उक्तवन्तः। ततः तस्मिन्नेव सूत्रे चूर्णशब्दमादाय चूर्णैः अवध्वंसते अवचूर्णयति इति पठितम्। एवञ्च सर्वेभ्यः शब्देभ्यः णिचि परतः रूपाणि दृष्टानि। चुरादिगणस्तु अस्माभिः पूर्वं पठितः एव। नाम चुरादिभ्यः इत्यपि उक्तं खलु सर्वान्ते सत्यापपाशरूपवीणातूल इत्यादि सूत्रे। अतः चुरादिगणीया व्यवस्था तु वयं पठित्वा आगताः स्मः एव। ततः अग्रे उक्तम् इष्ठवत् इति अतिदेशात् पुंवदभावादयः भवन्ति। अतः एनीम् आचष्टे एतयति इति। एतयति इति तु टेः लोपेनापि सिद्ध्यति। अतः वस्तुतः प्रकृते दरदमाचष्टे दारदयति इति प्रयोगः भवति इति अवगन्तव्यमिति तत्र ग्रन्थे उक्तं, व्याख्यात्रा च स्पष्टीकृतम्। ततः पृथुं प्रथयति, नाम पृथुम् आचष्टे प्रथयति इति। अतो नैव तत्र अचिरऋतः नैव रऋतो हलादेर्लघोः इत्यनेन रत्वं कृतं, रत्वम् अस्माभिः पठितं। तत्र रविधौ काचित् कारिकापि विशिष्टा अस्माभिः व्याख्यायां दृष्टा। पृथुं मृदुं भृशञ्चैव कृशञ्च दृढमेव च परिपूर्वं वृढञ्चैव षडेतान् रविधौ स्मरेत् इति। ततः परं तत्र पृथुं प्रथयति इत्यत्र उक्तं वृद्धौ सत्यां पूर्वं वा टिलोपः। एवं तत्र पूर्वं वृद्धौ सत्याम् अथवा पूर्वं टिलोपे वा रूपद्वयं तत्र भवति। नाम एकस्मिन् पक्षे तत्र अग्लोपित्वं सम्पद्यते, अपरस्मिन् पक्षे अग्लोपित्वं न सम्पद्यते। अतः तत्र अग्लोपित्वात् अपि पृथत् सन्वद्भावो भवति, अनग्लोपित्वात् अपप्रथत् इति सन्वद्भावाभावो भवति इति विशेषः तत्र दृष्टः। ततः मृदुमाचष्टे मृदयति इति प्रयोगः दृष्टः। अस्य च प्रयोगस्य तत्र रूपाणि अस्माभिः उच्यमानानि सन्ति। तत्र गतपाठे लटः आरभ्य लुङं यावत् रूपाणि अस्माभिः नैव आशीर्लिङ्गं यावत् रूपाणि अस्माभिः अत्र मृदि इति धातोः मृदि इति नामधातोः रूपाणि दृष्टानि। इदानीम् अग्रे तावत् अस्माभिः पठनीयं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अपि प्रथदिति वृद्धौ सत्यान् टिलोपे अग्लोपित्वाभावात् सन्वत्वे सन्यतः इति इत्त्वमिति भावः। अपप्रथदिति वृद्धेः पूर्वं टिलोपेन उकारस्य निवृत्तौ अग्लोपित्वात् सन्वत्वाभावे रूपम्। ततः उक्तम्
अबभ्रषदित्यादौ वृद्धेः पूर्वं पश्चात् वा टिलोपेऽपि अग्लोपित्वान् न सन्वत्वम् इति भावः इत्युक्तम्। तस्य अग्लोपित्वं भवत्येव इति एतावत्पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे नामधातुप्रकरणस्य 19 पाठः प्रवृत्तोऽभूत्। अधुना तावत् अस्माकं क्रमे नामधातुप्रकरणस्य तत्र 20तमः पाठः आरब्धो भवति। तत्र अग्रे 20तमस्य पाठस्य आरम्भे अत्र मृदुमाचष्टे इत्येतस्मिन् अर्थे मृदि इति धातोः आशिनिहन्तानि यानि रूपाणि उक्तानि, ततः अग्रे लुङि रूपाणि वदामः। लुङि अपि तत्र आदौ सन्वद्भावपक्षे इत्वादिकं भवति इति यत् पठितं, यः सिद्धान्तः गतपाठे विचारितः, तानि रूपाणि आदौ कथयामः। यद्यपि मूले तु अमं मृदत् इत्येकमेव दत्तमस्ति, आदौ इत्वपक्षे परस्मैपदे वदामः। अमिं मृदत्, अमिं मृदताम्, अमिं मृदन्, अमिं मृदः, अमिं मृदतम्, अमिं मृदत, अमिं मृदम्, अमिं मृदाव, अमिं मृदाम। आत्मनेपदपक्षे अमिं मृदत, अमिं मृदेताम्, अमिं मृदन्त, अमिं मृदथाः, अमिं मृदेथाम्, अमिं मृदध्वम्, अमिं मृदे, अमिं मृदावहि, अमिं मृदामहि। ततः लुङि परस्मैपदपक्षे अमं मृदत्, अमं मृदेताम्, अमं मृदत्, अमं मृदताम्, अमं मृदन्, अमं मृदः, अमं मृदतम्, अमं मृदत, अमं मृदम्, अमं मृदाव, अमं मृदाम। आत्मनेपदपक्षे अमं मृदत, अमं मृदेताम्, अमं मृदन्त, अमं मृदथाः, अमं मृदेथाम्, अमं मृदध्वम्, अमं मृदे, अमं मृदावहि, अमं मृदामहि इति इमानि अत्र रूपाणि भवन्ति। सम्यक्। ततः लृङ् लकारे रूपाणि वदामः। आदौ परस्मैपदपक्षे अम्रदयिष्यत्, अम्रदयिष्यत्, अम्रदयिष्यताम्, अम्रदयिष्यन्, अम्रदयिष्यः, अम्रदयिष्यतम्, अम्रदयिष्यत, अम्रदयिष्यम्, अम्रदयिष्याव, अम्रदयिष्याम। आत्मनेपदपक्षे अम्रदयिष्यत, अम्रदयिष्येताम्, अम्रदयिष्यन्त, अम्रदयिष्यथाः, अम्रदयिष्येथाम्, अम्रदयिष्यध्वम्, अम्रदयिष्ये, अम्रदयिष्यावहे, अम्रदयिष्ये, अम्रदयिष्यावहि, अम्रदयिष्यामहि। इमानि रूपाणि भवन्ति। इदानीम् अग्रे पश्यामः। अग्रे युगपत्रीणि रूपाणि कथयति व्याख्याता पश्यन्तु। मूले ग्रन्थकारः भृशं कृशं दृढं लटि कथयति। नाम अत्र सर्वत्रापि भ्रशि क्रशि द्रढि इति धातवः भवन्ति अण्यन्ताः। भृशम् आचष्टे, कृशम् आचष्टे, दृढम् आचष्टे इत्येतेषु अर्थेषु। अतः क्रमशः लटिरूपाणि उक्तवान् अस्ति। भ्रशयति, क्रशयति, द्रढयति। एवमेव लुङि अपि त्रीणि रूपाणि उक्तवान् अस्ति। अबभ्रशत्, अचक्रशत्, अदद्रढत्। समीचीनं। तत्र क्रमशः रूपाणि कथयामः। आदौ भृश इति शब्दात् णिचि सति भ्रशि इति णन्तः यः धातुः सम्पद्यते, तदीयानि रूपाणि कथयामः। मूले एकं रूपं दत्तमस्ति भ्रशयति। भ्रशयति, भ्रशयतः, भ्रशयन्ति, भ्रशयसि, भ्रशयथः, भ्रशयथ, भ्रशयामि, भ्रशयावः, भ्रशयामः। ततः लिटि भ्रशयाञ्चकार, भ्रशयाञ्चक्रतुः, भ्रशयान् नैव आत्मनेपदपक्षे अपि वक्तव्यानि खलु। भ्रशयते, भ्रशयेते, भ्रशयन्ते, भ्रशयसे, भ्रशयेथे, भ्रशयध्वे, भ्रशये, भ्रशयावहे, भ्रशयामहे। ततः लिटि परस्मैपदपक्षे भ्रशयाञ्चकार, भ्रशयाञ्चक्रतुः, भ्रशयाञ्चक्रुः, भ्रशयाञ्चकर्थ, भ्रशयाञ्चक्रतुः, भ्रशयाञ्चक्र, भ्रशयाञ्चकार, भ्रशयाञ्चकर, भ्रशयाञ्चकृव, भ्रशयाञ्चकृम। ततः लिटि परस्मैपदपक्षे
नैव भ्रशयाञ्चकार इति उक्तं खलु लिटि परस्मैपदपक्षे एकम् इदानीं भुवि लिटि भ्रशयां बभूव भ्रशयां बभूवतुः भ्रशयां बभूवुः भ्रशयां बभूविथ भ्रशयां बभूवथुः भ्रशयां बभूव भ्रशयां बभूव भ्रशयां बभूविव भ्रशयां बभूविम। ततः असिलिटि भ्रशयामास भ्रशयामासतुः भ्रशयामासुः भ्रशयामासिथ भ्रशयामासथुः भ्रशयामास भ्रशयामास भ्रशयामासिव भ्रशयामासिम। ततः आत्मनेपदपक्षे भ्रशयाञ्चक्रे भ्रशयाञ्चक्राते भ्रशयाञ्चक्रिरे भ्रशयाञ्चक्रिषे भ्रशयाञ्चक्राथे भ्रशयाञ्चक्रिड्वे भ्रशयाञ्चक्रे भ्रशयाञ्चक्रिवहे भ्रशयाञ्चक्रिमहे। लुटि परस्मैपदपक्षे भ्रशयिता भ्रशयितारौ भ्रशयितारः भ्रशयितासे नैव भ्रशयितासि भ्रशयितास्थः भ्रशयितास्थ भ्रशयितास्मि भ्रशयितास्वः भ्रशयितास्मः। आत्मनेपदपक्षे भ्रशयिता भ्रशयितारौ भ्रशयितारः भ्रशयितासे भ्रशयितासाथे भ्रशयिताध्वे भ्रशयिताहे भ्रशयितास्वहे भ्रशयितास्महे। ततः लृटि परस्मैपदपक्षे भ्रशयिष्यति भ्रशयिष्यतः भ्रशयिष्यन्ति भ्रशयिष्यसि भ्रशयिष्यत्थः भ्रशयिष्यथ भ्रशयिष्यामि भ्रशयिष्यावः भ्रशयिष्यामः। आत्मनेपदपक्षे भ्रशयिष्यते भ्रशयिष्येते भ्रशयिष्यन्ते भ्रशयिष्यसे भ्रशयिष्येथे भ्रशयिष्यद्वे भ्रशयिष्ये भ्रशयिष्यावहे भ्रशयिष्यामहे। लोटि परस्मैपदपक्षे भ्रशयतु भ्रशयतात् भ्रशयतां भ्रशयन्तु भ्रशय भ्रशयतात् भ्रशयतं भ्रशयत भ्रशयानि भ्रशयाव भ्रशयाम। आत्मनेपदपक्षे भ्रशयतां भ्रशयेतां भ्रशयन्तां भ्रशयस्व भ्रशयेथां भ्रशयध्वं भ्रशयै भ्रशयावहै भ्रशयामहै। ततः लङि परस्मैपदपक्षे अभ्रशयत् अभ्रशयताम् अभ्रशयन् अभ्रशयः अभ्रशयतम् अभ्रशयत अभ्रशयम् अभ्रशयाव अभ्रशयाम। आत्मनेपदपक्षे अभ्रशयता अभ्रशयेताम् अभ्रशयन्त अभ्रशयथाः अभ्रशयेथाम् अभ्रशयध्वम् अभ्रशये अभ्रशयावहि अभ्रशयामहि। विधिलिङि परस्मैपदपक्षे भ्रशयेत् भ्रशयेतां भ्रशयेयुः भ्रशयेः भ्रशयेतं भ्रशयेत भ्रशयेयं भ्रशयेव भ्रशयेम। आत्मनेपदपक्षे भ्रशयेत भ्रशयेयातां भ्रशयेरन् भ्रशयेथाः भ्रशयेयाथां भ्रशयेध्वं भ्रशयेय भ्रशयेवहि भ्रशयेमहि। ततः अग्रे लिटि परस्मैपदपक्षे भ्रश्यात् भ्रश्यास्तां भ्रश्यासुः भ्रश्याः भ्रश्यास्तं भ्रश्यास्त भ्रश्यासं भ्रश्यास्व भ्रश्यास्म। आत्मनेपदपक्षे भ्रशयिषीष्ट भ्रशयिषीयास्तां भ्रशयिषीरन् भ्रशयिषीष्ठाः भ्रशयिषीयास्थां भ्रशयिषीड्वं भ्रशयिषीय भ्रशयिषीवहि भ्रशयिषीमहि। ततः लुङि परस्मैपदपक्षे अबभ्रशत् अबभ्रशताम् अबभ्रशन् अबभ्रशः अबभ्रशतम् अबभ्रशत अबभ्रशम् अबभ्रशाव अबभ्रशाम। आत्मनेपदपक्षे अबभ्रशत अबभ्रशेताम् अबभ्रशन्त अबभ्रशथाः अबभ्रशेथाम् अबभ्रशध्वम् अबभ्रशे अबभ्रशावहि अबभ्रशामहि। ततः लृङि परस्मैपदपक्षे अभ्रशयिष्यत् अभ्रशयिष्यताम् अभ्रशयिष्यन् अभ्रशयिष्यः अभ्रशयिष्यतम् अभ्रशयिष्यत अभ्रशयिष्यम् अभ्रशयिष्याव अभ्रशयिष्याम। आत्मनेपदपक्षे अभ्रशयिष्यत अभ्रशयिष्येताम् अभ्रशयिष्यन्त अभ्रशयिष्यथाः अभ्रशयिष्येथाम् अभ्रशयिष्यध्वम् अभ्रशयिष्ये अभ्रशयिष्यावहि अभ्रशयिष्यामहि। अग्रे कृशम् आचष्टे इत्यस्मर्थ कृशयति अचक्रशत् इति लटः लुङः च एकमेकं रूपं दत्तमस्ति। रूपाणि वदामः। क्रशि नाम तत्र ऋतोहलादेर्लघोः इति सर्वं कृत्वा णिचि परतः क्रशि इति भवति। तिलोपादिकं च सर्वं विधाय
तर्हि क्रषि इत्येतस्य लटिपरस्मैपदपक्षे क्रशयति कृषयतः कृषयन्ति कृषयसि कृषयर्थः कृषयथ कृषयामि कृषयावः कृषयामः आत्मनेपदपक्षे कृषयते कृषयेते कृषयन्ते कृषयसे कृषयेथे कृषयध्वे कृषये कृषयावहे कृषयामहे। ततः लिटिपरस्मैपदपक्षे कृषयाञ्चकार कृषयाञ्चक्रतुः कृषयाञ्चक्रुः कृषयाञ्चकर्थ कृषयाञ्चक्रतुः कृषयाञ्चक्र कृषयाञ्चकार कृषयाञ्चकर कृषयाञ्चक्रुव कृषयाञ्चक्रुम। ततः भुवि लिटि कृषयां बभूव कृषयां बभूवतुः कृषयां बभूवुः कृषयां बभूविथ कृषयां बभूवथुः कृषयां बभूव कृषयां बभूव कृषयां बभूविव कृषयां बभूविम। असिलिटि कृषयामास कृषयामासतुः कृषयामासुः कृषयामासिथ कृषयामासतुः कृषयामास कृषयामास कृषयामासिव कृषयामासिम। ततः लुटिपरस्मैपदपक्षे कृषयिता कृषयितारौ कृषयितारः कृषयितासि कृषयितास्थः कृषयितास्थ कृषयितास्मि कृषयितास्वः कृषयितास्मः। आत्मनेपदपक्षे कृषयिता कृषयितारौ कृषयितारः कृषयितासे कृषयितासाथे कृषयिताध्वे कृषयिताहे कृषयितास्वहे कृषयितास्महे। ततः लृटिपरस्मैपदपक्षे कृषयिष्यति कृषयिष्यतः कृषयिष्यन्ति कृषयिष्यसि कृषयिष्यथः कृषयिष्यथ कृषयिष्यामि कृषयिष्यावः कृषयिष्यामः। आत्मनेपदपक्षे कृषयिष्यते कृषयिष्येते कृषयिष्यन्ते कृषयिष्यसे कृषयिष्येथे कृषयिष्यध्वे कृषयिष्ये कृषयिष्यावहे कृषयिष्यामहे। ततः लोटिपरस्मैपदपक्षे कृषयतु कृषयतात् कृषयतां कृषयन्तु कृषय कृषयतात् कृषयतं कृषयत कृषयानि कृषयाव कृषयाम। आत्मनेपदपक्षे कृषयतां कृषयेतां कृषयन्तां कृषयस्व कृषयेथां कृषयध्वं कृषयै कृषयावहै कृषयामहै। ततः लङिपरस्मैपदपक्षे अक्रशयत् अक्रशयताम् अक्रशयन् अक्रशयः अक्रशयतम् अक्रशयत अक्रशयम् अक्रशयाव अक्रशयाम। आत्मनेपदपक्षे अक्रशयत अक्रशयेताम् अक्रशयन्त अक्रशयथाः अक्रशयेथाम् अक्रशयध्वम् अक्रशये अक्रशयावहि अक्रशयामहि। विधिलिङ्गिपरस्मैपदपक्षे कृषयेत् कृषयेतां कृषयेयुः कृषयेः कृषयेतं कृषयेत कृषयेयं कृषयेव कृषयेम। आत्मनेपदपक्षे कृषयेत कृषयेयातां कृषयेरन् कृषयेथाः कृषयेयाथां कृषयेध्वं कृषयेय कृषयेवहि कृषयेमहि। ततः आशीलिङ्गिपरस्मैपदपक्षे कृष्यात् कृष्यास्तां कृष्यासुः कृष्याः कृष्यास्तं कृष्यास्त कृष्यासं कृष्यास्व कृष्यास्म। आत्मनेपदपक्षे कृषयिषीष्ट कृषयिषीयास्तां कृषयिषीरन् कृषयिषीष्ठाः कृषयिषीयास्थां कृषयिषीढ्वं कृषयिषीय कृषयिषीवहि कृषयिषीमहि। ततः लुङिपरस्मैपदपक्षे अचक्रशत् अचक्रशताम् अचक्रशन् अचक्रशः अचक्रशतम् अचक्रशत अचक्रशम् अचक्रशाव अचक्रशाम। आत्मनेपदपक्षे अचक्रशत अचक्रशेताम् अचक्रशन्त अचक्रशथाः अचक्रशेथाम् अचक्रशध्वम् अचक्रशे अचक्रशावहि अचक्रशामहि। इति लुङि। आशीलिङ्गिपरस्मैपदपक्षे अक्रशयिष्यत् अक्रशयिष्यताम् अक्रशयिष्यन् अक्रशयिष्यः अक्रशयिष्यतम् अक्रशयिष्यत अक्रशयिष्यम् अक्रशयिष्याव अक्रशयिष्याम। आत्मनेपदपक्षे अक्रशयिष्यत अक्रशयिष्येताम् अक्रशयिष्यन्त अक्रशयिष्यथाः अक्रशयिष्येथाम् अक्रशयिष्यध्वम् अक्रशयिष्ये अक्रशयिष्यावहि अक्रशयिष्यामहि। ततः अग्रे द्रढयति इति दत्तमस्ति। तद् दृढम् आचष्टे अस्य लुङि अपि अदद्रढत् इति एवं खलु रूपाणि वदामः। दृढ इत्यस्मात् णीचि रभावे च सति नाम ऋतोः हलादेर्लभो इत्यादिकं कृत्वा द्रढि इति धातुः भवति। अस्य लङि
लिटि परस्मैपदपक्षे द्रढयति द्रढयतः द्रढयन्ति, द्रढयसि द्रढयथः द्रढयथ, द्रढयामि द्रढयावः द्रढयामः। आत्मनेपदपक्षे द्रढयते द्रढयेते द्रढयन्ते, द्रढयसे द्रढयेथे द्रढयध्वे, द्रढये द्रढयावहे द्रढयामहे। ततः लिटि परस्मैपदपक्षे द्रढयाञ्चकार द्रढयाञ्चक्रतुः द्रढयाञ्चक्रुः, द्रढयाञ्चकर्थ द्रढयाञ्चक्रतुः द्रढयाञ्चक्र, द्रढयाञ्चकार द्रढयाञ्चकर द्रढयाञ्चकृव द्रढयाञ्चकृम। ततः आत्मनेपदपक्षे द्रढयाञ्चक्रे द्रढयाञ्चक्राते द्रढयाञ्चक्रिरे, द्रढयाञ्चक्रिषे द्रढयाञ्चक्राथे द्रढयाञ्चक्रिड्भे, द्रढयाञ्चक्रे द्रढयाञ्चक्रिवहे द्रढयाञ्चक्रिमहे। भूलिटि द्रढयां बभूव दृढयां बभूवतुः दृढयां बभूवुः, दृढयां बभूविथ दृढयां बभूवथुः दृढयां बभूव, दृढयां बभूव दृढयां बभूविव दृढयां बभूविम। ततः असिलिटि दृढयामास दृढयामासतुः दृढयामासुः, दृढयामासिथ दृढयामासथुः दृढयामास, दृढयामास दृढयामासिव दृढयामासिम। लुटि परस्मैपदपक्षे नैव लिटि आत्मनेपदपक्षे अपि वदामः। दृढयाञ्चक्रे दृढयाञ्चक्राते दृढयाञ्चक्रिरे, दृढयाञ्चक्रिषे दृढयाञ्चक्राथे दृढयाञ्चक्रिड्भे, दृढयाञ्चक्रे दृढयाञ्चक्रिवहे दृढयाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे दृढयिता दृढयितारौ दृढयितारः, दृढयितासि दृढयितास्थः दृढयितास्थ, दृढयितास्मि दृढयितास्वः दृढयितास्मः। ततः आत्मनेपदपक्षे दृढयिता दृढयितारौ दृढयितारः, दृढयितासे दृढयितासाथे दृढयिताद्वे, दृढयिताहे दृढयितास्वहे दृढयितास्महे। ततः लृटि परस्मैपदपक्षे दृढयिष्यति दृढयिष्यतः दृढयिष्यन्ति, दृढयिष्यसि दृढयिष्यत्थः दृढयिष्यथ, दृढयिष्यामि दृढयिष्यावः दृढयिष्यामः। आत्मनेपदपक्षे दृढयिष्यते दृढयिष्येते दृढयिष्यन्ते, दृढयिष्यसे दृढयिष्येथे दृढयिष्यध्वे, दृढयिष्ये दृढयिष्यावहे दृढयिष्यामहे। ततः लोटि परस्मैपदपक्षे दृढयतु दृढयतात् दृढयतां दृढयन्तु, दृढय दृढयतात् दृढयतं दृढयत, दृढयानि दृढयाव दृढयाम। आत्मनेपदपक्षे परस्मैपदपक्षे उक्तानि। अधुना आत्मनेपदपक्षे दृढयतां दृढयेतां दृढयन्तां, दृढयस्व दृढयेथां दृढयध्वं, दृढयै दृढयावहै दृढयामहै। ततः लङि परस्मैपदपक्षे अद्रढयत् अद्रढयताम् अद्रढयन्, अद्रढयः अद्रढयतम् अद्रढयत, अद्रढयम् अद्रढयाव अद्रढयाम। आत्मनेपदपक्षे अद्रढयत अद्रढयेताम् अद्रढयन्त, अद्रढयथाः अद्रढयेथाम् अद्रढयध्वम्, अद्रढये अद्रढयावहि अद्रढयामहि। ततः विधिलिङ्गि परस्मैपदपक्षे दृढयेत् दृढयेतां दृढयेयुः, दृढयेः दृढयेतं दृढयेत, दृढयेयं दृढयेव दृढयेम। आत्मनेपदपक्षे दृढयेत दृढयेयातां दृढयेरन्, दृढयेथाः दृढयेयाथां दृढयेध्वं, दृढयेय दृढयेवहि दृढयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे दृढ्या दृढ्यास्तां दृढ्यासुः, दृढ्याः दृढ्यास्तं दृढ्यास्त, दृढ्यासं दृढ्यास्व दृढ्यास्म। आत्मनेपदपक्षे दृढयिषेष्ठ दृढयिषीयास्तां दृढयिषीरन्, दृढयिषेष्ठाः दृढयिषीयास्थां दृढयिषीढ्वं, दृढयिषीय दृढयिषीवहि दृढयिषीमहि। ततः लुङि परस्मैपदपक्षे अदद्रढत् अदद्रढताम् अदद्रढन्, अदद्रढः अदद्रढतम् अदद्रढत, अदद्रढम् अदद्रढाव अदद्रढहम। आत्मनेपदपक्षे अदद्रढता अदद्रढेताम् अदद्रढन्त, अदद्रढथाः अदद्रढेथाम् अदद्रढध्वम्, अदद्रढे अदद्रढावहि अदद्रढामहि। ततः लृङि परस्मैपदपक्षे अद्रढयिष्यत् अद्रढयिष्यताम् अद्रढयिष्यन्, अद्रढयिष्यः अद्रढयिष्यतम् अद्रढयिष्यत, अद्रढयिष्यम् अद्रढयिष्याव अद्रढयिष्यामि। आत्मनेपदपक्षे अद्रढयिष्यत अद्रढयिष्येताम् अद्रढयिष्यन्त,
अद्रढयिष्यथाः अद्रढयिष्येथाम् अद्रढयिष्यध्वम् अद्रढयिष्ये अद्रढयिष्यावहि अद्रढयिष्यामहि इति इमानि रूपाणि भवन्ति स्म। इदानीं परिपूर्वकस्य वृढ इत्येतस्यापि रूपाणि अग्रे उच्यमानानि सन्ति। तत्र अस्माभिः पूर्वं पठितं खलु श्लोके परिपूर्वं वृढञ्चैव षडेतान् रविधौ स्मरेत्। अतः अयं पूर्वकतया वृढ इत्यपि स्मर्यते रविधौ इति भावः। तत्र परिव्रढयति परिविसर्गपूर्वक वृढ इत्येतस्मात् तत्र णिचि रत्वे च सति परिव्रढि इति ण्यन्तः नामधातुः सिद्धो भवति। एवं खलु परिवृढम् आचष्टे अर्थात् परिपक्वतायाः आख्यानं करोति इति भावः। तत्र लटिपरस्मैपदपक्षे परिव्रढयति परिव्रढयतः परिव्रढयन्ति परिव्रढयसि परिव्रढयथः परिव्रढयथ परिव्रढयामि परिव्रढयावः परिव्रढयामः। ततः आत्मनेपदपक्षे परिव्रढयते परिव्रढयेते परिव्रढयन्ते परिव्रढयस्ये परिव्रढयेथे परिव्रढयत्थे परिव्रढये परिव्रढयावहे परिव्रढयामहे। ततः लिटिपरस्मैपदपक्षे परिव्रढयाञ्चकार परिव्रढयाञ्चक्रतुः परिव्रढयाञ्चक्रुः परिव्रढयाञ्चकर्थ परिव्रढयाञ्चक्रतुः परिव्रढयाञ्चक्र परिव्रढयाञ्चकार परिव्रढयाञ्चकर परिव्रढयाञ्चकृव परिव्रढयाञ्चकृम। ततः भुविलिटि परिव्रढयां बभूव परिव्रढयां बभूवतुः परिव्रढयां बभूवुः परिव्रढयां बभूविथ परिव्रढयां बभूवथुः परिव्रढयां बभूव परिव्रढयां बभूविथ परिव्रढयां नैव परिव्रढयां बभूव परिव्रढयां बभूविव परिव्रढयां बभूविम। असिलिटि परिव्रढयामास परिव्रढयामासतुः परिव्रढयामासुः परिव्रढयामासिथ परिव्रढयामासथुः परिव्रढयामास परिव्रढयामास परिव्रढयामासिव परिव्रढयामासिम। लुटिपरस्मैपदपक्षे परिव्रढयिता परिव्रढयितारो परिव्रढयितारः परिव्रढयितासि परिव्रढयितास्थः परिव्रढयितास्थ परिव्रढयितास्मि परिव्रढयितास्वः परिव्रढयितास्मः। ततः आत्मनेपदपक्षे परिव्रढयिता परिव्रढयितारो परिव्रढयितारः परिव्रढयितासे परिव्रढयितासाथे परिव्रढयिताद्वे परिव्रढयिताहे परिव्रढयितास्वहे परिव्रढयितास्महे। ततः लृटि परस्मैपदपक्षे परिव्रढयिष्यति परिव्रढयिष्यतः परिव्रढयिष्यन्ति परिव्रढयिष्यसि परिव्रढयिष्यत्थः परिव्रढयिष्यथ परिव्रढयिष्यामि परिव्रढयिष्यावः परिव्रढयिष्यामः। आत्मनेपदपक्षे परिव्रढयिष्यते परिव्रढयिष्येते परिव्रढयिष्यन्ते परिव्रढयिष्यसे परिव्रढयिष्येथे परिव्रढयिष्यध्वे परिव्रढयिष्ये परिव्रढयिष्यावहे परिव्रढयिष्यामहे। ततः लोटिपरस्मैपदपक्षे परिव्रढयतु परिव्रढयतात् परिव्रढयतां परिव्रढयन्तु परिव्रढय परिव्रढयतात् परिव्रढयतं परिव्रढयत परिव्रढय परिव्रढयानि परिव्रढयाव परिव्रढयाम। आत्मनेपदपक्षे परिव्रढयतां परिव्रढयेतां परिव्रढयन्तां परिव्रढयस्व परिव्रढयेथां परिव्रढयध्वं परिव्रढयै परिव्रढयावहै परिव्रढयामहै। ततः तत्र अग्रे लुङः एवं परस्मैपदपक्षे नैव लुङ् न भवति अग्रे लोटः अनन्तरं तु लङ् भवति। अतः अत्र तदेव धातोः पूर्वमेव विसर्गः उपसर्गसमानाकारकं पूर्वं तु पृथक् क्रियते। पर्यव्रढयत् पर्यव्रढयतां पर्यव्रढयन् पर्यव्रढयः पर्यव्रढयतं पर्यव्रढयत
पर्यव्रढयं पर्यव्रढयाव पर्यव्रढयाम आत्मनेपदपक्षे पर्यव्रढयत पर्यव्रढयेतां पर्यव्रढयन्त पर्यव्रढयथाः पर्यव्रढयेतां पर्यव्रढयध्वं पर्यव्रढये पर्यव्रढयावहि पर्यव्रढयामहि। ततः विधिलिङ्गपरस्मैपदपक्षे परिव्रढयेत् परिव्रढयेतां परिव्रढयेयुः परिव्रढयेः परिव्रढयेतं परिव्रढयेत परिव्रढयेयं परिव्रढयेव परिव्रढयेम आत्मनेपदपक्षे परिव्रढयेत परिव्रढयेयातां परिव्रढयेरन् परिव्रढयेथाः परिव्रढयेयाथां परिव्रढयेध्वं परिव्रढयेय परिव्रढयेवहि परिव्रढयेमहि। आशीलिङ्गपरस्मैपदपक्षे परिव्रढ्यात् परिव्रढ्यास्तां परिव्रढ्यासुः परिव्रढ्याः परिव्रढ्यास्तं परिव्रढ्यास्त परिव्रढ्यासं परिव्रढ्यास्व परिव्रढ्यास्म आत्मनेपदपक्षे परिव्रढयिषीष्ट परिव्रढयिषीयास्तां परिव्रढयिषीरन् परिव्रढयिषीष्ठाः परिव्रढयिषीयास्थां परिव्रढयिषीढ्वं परिव्रढयिषीय परिव्रढयिषीवहि परिव्रढयिषीमहि। ततः लुङिपरस्मैपदपक्षे एवं पर्यवव्रढत् पर्यवव्रढतां पर्यवव्रढन् पर्यवव्रढः पर्यवव्रढतं पर्यवव्रढता पर्यवव्रढं पर्यवव्रढाव पर्यवव्रढाम आत्मनेपदपक्षे पर्यवव्रढता पर्यवव्रढेतां पर्यवव्रढन्त पर्यवव्रढथाः पर्यवव्रढेथां पर्यवव्रढध्वं पर्यवव्रढे पर्यवव्रढावहि पर्यवव्रढामहि। लृङि परस्मैपदपक्षे पर्यवव्रढयिष्यत् एवं खलु एवं न पर्यव्रढयिष्यत् पर्यव्रढयिष्यतां पर्यव्रढयिष्यन् पर्यव्रढयिष्यं पर्यव्रढयिष्यः पर्यव्रढयिष्यतं पर्यव्रढयिष्यत पर्यव्रढयिष्यं पर्यव्रढयिष्याव पर्यव्रढयिष्याम। ततः आत्मनेपदपक्षे पर्यव्रढयिष्यत पर्यव्रढयिष्येतां पर्यव्रढयिष्यन्त पर्यव्रढयिष्यथाः पर्यव्रढयिष्येथां पर्यव्रढयिष्यध्वं पर्यव्रढयिष्ये पर्यव्रढयिष्यावहि पर्यव्रढयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे कः विशेषः उच्यमानः अस्ति इति पश्यामः। कथयति ऊढिम् आख्यत् औजिढत् साक्षादेव लुङि प्रवेशः कृतः वर्तते। वयम् इतः पूर्वं लडादिष्वपि रूपाणि वदिष्यामः। तत्र व्याख्यातारं पश्यामः। आदौ कथयति औजिढत् इति यद्यपि लुङि विशेषः वक्ष्यते ततः पूर्वं नाम अत्र कः ण्यन्तः धातुः भवति तदपि पश्यामः। अत्र कथयति व्याख्याता वः धातोः क्तिनि प्रादुः इत्यत्र ऊढिशब्दः पठितः खलु तस्य अत्र उच्यते विषये तस्मिन् विषये उच्यते। कथयति वः धातोः क्तिनि ढत्वधत्वष्टुत्वढलोपेषु ऊढिः एवं खलु इति शब्दः सिद्धः भवति। समीचीनम्। अग्रे तस्मात् णौ तिलोपे ऊढि इति ण्यन्तात् ऊढि इति ण्यन्तः भवति। ण्यन्तात् लुङि तु वयं ण्यन्तात् लुङि तु वयं लुङ्लकारे एव द्रक्ष्यामः। ततः पूर्वम् अन्यानि अपि रूपाणि भवन्ति अत्र खलु तान्यपि रूपाणि साधयामः। तत्र आदौ लटि तत्रापि परस्मैपदपक्षे ऊढयति ऊढयतः ऊढयन्ति ऊढयसि ऊढयथः ऊढयथ ऊढयामि ऊढयावः ऊढयामः। ततः आत्मनेपदपक्षे ऊढयते ऊढयेते ऊढयन्ते ऊढयसे ऊढयेथे ऊढयध्वे ऊढये ऊढयावहे ऊढयामहे। ततः लिटि परस्मैपदपक्षे ऊढयाञ्चकार ऊढयाञ्चक्रतुः ऊढयाञ्चक्रुः ऊढयाञ्चकर्थ ऊढयाञ्चक्रतुः ऊढयाञ्चक्र ऊढयाञ्चकार ऊढयाञ्चकर ऊढयाञ्चकृव ऊढयाञ्चकृम। ततः
अग्रे भुविलिटि ऊढयां बभूव ऊढयां बभूवतुः ऊढयां बभूवुः ऊढयां बभूविथ ऊढयां बभूवथुः ऊढयां बभूव ऊढयां बभूव ऊढयां बभूविव ऊढयां बभूविम। समीचीनम्। असिलिटि ऊढयामास ऊढयामासतुः ऊढयामासुः ऊढयामासिथ ऊढयामासथुः ऊढयामास ऊढयामास ऊढयामासिव ऊढयामासिम। एवं खलु। आत्मनेपदपक्षे ऊढयाञ्चक्रे ऊढयाञ्चक्राते ऊढयाञ्चक्रिरे ऊढयाञ्चक्रिषे ऊढयाञ्चक्राथे ऊढयाञ्चक्रिढ्वे ऊढयाञ्चक्रे ऊढयाञ्चक्रिवहे ऊढयाञ्चक्रिमहे। लुटि परस्मैपदपक्षे ऊढयिता ऊढयितारौ ऊढयितारः ऊढयितासि ऊढयितास्थः ऊढयितास्थ ऊढयितास्मि ऊढयितास्वः ऊढयितास्मः। आत्मनेपदपक्षे ऊढयिता ऊढयितारौ ऊढयितारः ऊढयितासे ऊढयितासाथे ऊढयिताद्भे ऊढयिताहे ऊढयितास्वहे ऊढयितास्महे। ततः लृटि परस्मैपदपक्षे ऊढयिष्यति ऊढयिष्यतः ऊढयिष्यन्ति ऊढयिष्यसि ऊढयिष्यत्थः ऊढयिष्यथ ऊढयिष्यामि ऊढयिष्यावः ऊढयिष्यामः। आत्मनेपदपक्षे ऊढयिष्यते ऊढयिष्येते ऊढयिष्यन्ते ऊढयिष्यसे ऊढयिष्येथे ऊढयिष्यद्भे ऊढयिष्ये ऊढयिष्यावहे ऊढयिष्यामहे। ततः लोटि परस्मैपदपक्षे ऊढयतु ऊढयतात् ऊढयताम् ऊढयन्तु बहुवचने ऊढयन्तु। ततः ऊढय ऊढयतात् ऊढयतम् ऊढयत ऊढयानि ऊढयाव ऊढयाम। आत्मनेपदपक्षे ऊढयताम् ऊढयेताम् ऊढयन्ताम् ऊढयस्व ऊढयेथाम् ऊढयध्वम् ऊढयै ऊढयावहै ऊढयामहै। ततः आडजादिनाम् आटश्च इति लङि परस्मैपदपक्षे औढयत् औढयताम् औढयन् औढयः औढयतम् औढयत औढयम् औढयाव औढयाम। आत्मनेपदपक्षे औढयत औढयेताम् औढयन्ता औढयथाः औढयेथाम् औढयध्वम् औढये औढयावहि औढयामहि। तथा विधिलिङ्गि परस्मैपदपक्षे ऊढयेत् ऊढयेताम् ऊढयेयुः ऊढयेः ऊढयेतम् ऊढयेत ऊढयेयम् ऊढयेव ऊढयेम। आत्मनेपदपक्षे ऊढयेत ऊढयेयाताम् ऊढयेरन् ऊढयेथाः ऊढयेयाथाम् ऊढयेध्वम् ऊढयेय ऊढयेवहि ऊढयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे ऊढ्यात् ऊढ्यास्ताम् ऊढ्यासुः ऊढ्याः ऊढ्यास्तम् ऊढ्यास्ता ऊढ्यासम् ऊढ्यास्व ऊढ्यास्म। आत्मनेपदपक्षे ऊढयिषीष्ठ ऊढयिषीयास्ताम् ऊढयिषीर्न् ऊढयिषीष्ठाः ऊढयिषीयास्थाम् ऊढयिषीढ्वम् ऊढयिषीय ऊढयिषीवहि ऊढयिषीमहि। ततः अग्रे लुङ् तदेव लुङि विशेषः उच्यमानः अस्ति खलु। ऊढिम् आख्यत् औजिढत् इति। इदानीं व्याख्यानं प्रति आगच्छामः। कथयति तस्मात् णौ टिलोपे ऊढि इति ण्यन्ता लुङि। एवं खलु। ऊढि लुङ् ऊढि तिप् ऊढि त् एवं खलु। इतश्च ऊढि च्लि च्लेः चङ् एवं खलु। ततः ऊढि चङ्केन निश्चितरूपे कृते चङ् एवं खलु। अग्रे कथयति चङि का स्थितिः। ऊढि आ तु आटि वृद्धौ अर्थात् आटश्च आटि अर्थात् आडजातीनां वृद्धौ अर्थात् आटश्च कथयति औढि अत् इति स्थिते औढि अत् इति स्थितिः जाता वर्तते। लक्ष्यं किमस्ति औजिढत् इति अस्ति। कथयति इति स्थिते प्रक्रियां दर्शयति। ढत्वादीनां कथयति ढत्वादीनाम् असिद्धत्वात् एवं खलु। यतोहि क्तिनि परतः वः धातोः क्तिनि परतः क्तिनः क्तिनि परतः तत्र वः धातोः ढत्वं विहितं खलु। ततः तत्र सम्प्रसारणम् अपि वक्तव्यं खलु। एषः सम्प्रसारणं नोक्तवान् वा इति न वा। तत्र यतः
ऊह वितर्के इति धातोः क्तिन् प्रत्ययः भवति। होढः इत्यनेन ढत्वं भवति। वढति जशस्थोर्धोधः इत्यनेन तकारः धकारः भवति। वढद्धि एवं खलु ष्टुत्वेन ढकारः भवति। वढ्ढि प्रथमढकारस्य लोपः भवति। वाह तत्र प्रकृते सम्प्रसारणमपि वक्तव्यं। सम्प्रसारणं विना कथं वा तत्र उ इति आगच्छेत्, एवं खलु। क्षन्तव्यः तथा नास्ति। वः धातुः वस्तुतः व्याख्यात्रा स्वीकृतः वर्तते। वः धातुः स्वीक्रियते चेत् तर्हि तु सम्प्रसारणं भवत्येव। अन्यथा ऊह वितर्के इत्यपि अस्ति खलु धातुः, सः धातुः स्वीक्रियते तर्हि तु आदौ एव तत्र ऊकारः वर्तते, एवं खलु। उभयथा वः धातोः सम्प्रसारणे सति ऊह धातुं स्वीकुर्मः चेत् तर्हि तत्र तु स्वाभाव्येनैव ऊकारः वर्तते। सम्यक् अस्तु। तर्हि कथयति औढि अत। आं तर्हि ढत्वादयः क्व कृताः नाम तदेव धातोः हकारस्य ढत्वं, तदनन्तरं धत्वं, ष्टुत्वं, ढोडेलोपः, पूर्वस्य ढलोपे पूर्वस्य दीर्घोण इत्यादिकं सर्वं कृत्वा कथयति ढत्वादीनां मूले द्रष्टव्यं। ढत्वादीनाम् असिद्धत्वात् हति शब्दस्य द्वित्वम् इति उच्यमानं वर्तते। ऊह धातुं वा स्वीकुर्मः, वः इति धातुं वा स्वीकुर्मः, यतः सम्प्रसारणानन्तरं तु उभयत्रापि समाना एव स्थितिः लभ्यते। तर्हि किमुच्यते? ढत्वादीनाम् असिद्धत्वात् हति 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 इत्यस्य द्वित्वम्, एवं खलु। अजादेर्द्वितीयस्य इति खलु पठितं। कथयति व्याख्याता कथयति ढलोपानाम् असिद्धत्वात् अजादेर्द्वितीयस्य इति हतिशब्दस्य द्वित्वमित्यर्थः, एवं खलु। तथा चेत् तर्हि तत्र स्थितिः का जायते? औ हति हति अत, एवं खलु। इत्युक्तं नाम इति अयं विशेषः कोक्तः ततः पूर्वं किमपि अन्यद् अपि उच्यमानमस्ति खलु। मूले पश्यन्तु। पूर्वत्रासिद्धीयम् अद्वित्वे इति तु अनित्यम् इत्युक्तं। नाम पूर्वत्रासिद्धीयम् अद्वित्वे नाम पूर्वत्रासिद्धीयं नाम द्वित्वे न पूर्वत्रासिद्धीयम् इति नाम पूर्वं प्रतिप्रशास्त्रस्य असिद्धत्वं भवति इति तु अत्र न प्रवर्तते, एवं खलु। नाम तत्र द्वित्वदृष्टौ ढत्वादयः असिद्धाः स्युः इति न वक्तव्यं। यतोहि पूर्वत्रासिद्धीयम् असिद्धाः स्युः इति खलु। यतोहि पूर्वत्रासिद्धीयम् अद्वित्वे नाम द्वित्वे पूर्वत्रासिद्धीयम् इति न प्रवर्तते। नाम पूर्वत्रासिद्धम् इति नियमः द्वित्वे कर्तव्ये न प्रवर्तते, अद्वित्वे इति खलु उक्तम्। नाम ढत्वादयः असिद्धाः न भवेयुः यदि पूर्वत्रासिद्धीयं तत्र पूर्वत्रासिद्धीयमद्वित्वे इति यदि प्रवर्तेत इति विषयः। परन्तु तेषाम् असिद्धत्वं तु अपेक्षितं। तेषाम् असिद्धत्वे सत्येव नाम पूर्वत्रासिद्धमित्येतस्य प्रवृत्तिः अपेक्षिता। यतः तेषां ढत्वादीनाम् असिद्धत्वे सत्येव तत्र हति इति शब्दस्य द्वित्वं भविष्यति, अन्यथा कथम्, एवं खलु। इत्युक्तं कोक्तं कथयति लुग्विकरणप्रक्रियायाम् ऊर्णुय धाताविति शेषः। ऊर्णुय धातुपठनवेलायां वयं पूर्वं पठित्वा आगताः स्मः यत् पूर्वत्रासिद्धीयमद्वित्वे इति तु अनित्यं भवति। तत्र अस्य अनित्यतायाम् अस्माभिः लिङ्गमपि दृष्टं, सशास्त्रं तत्र व्यवस्था दृष्टा। सम्यक् कथयति एवञ्च हति शब्दस्य द्वित्वे का स्थितिः जायते? औ हति हति अत कथयति हलादिशेषे औ हि
खलु औ हि स्ति औ हि स्ति अत एवं किल। ततः कथयति अग्रे कुहोश्चुः इति हस्य च्युत्वमिति भावः। नाम कुहोश्चुः यः वर्तते हस्य च्युत्वं भवति, जकारः आगत्य तिष्ठति। औ जि हत औजि ढत् इति अस्ति खलु, वस्तुतः तद्धत्वं तु अस्ति एव, एवं खलु। ढि इति अस्ति, द्वित्वे कर्तव्ये एव इदम् उच्यते, एवं खलु। यतः पूर्वमारब्धा स्थितिः का आसीत्, औ ढि अत इति, अत्र ढत्वानन्तरं ढि इति यद् रूपं लब्धं वर्तते तस्य द्वित्वे कर्तव्ये असिद्धत्वम् उच्यते। अतः ति इत्येतस्य द्वित्वं भवति वा न वा। तर्हि प्रकृते अभ्यासः यः वर्तते तस्य तु कुहोर्चु इत्यादिकं कृत्वा जि इति लभ्यते, परतः सः ढि तु तथैव स्थास्यति, एवं खलु। अतः द्वित्वे कर्तव्ये ढत्वादयः असिद्धत्वं भजन्ते। वस्तुतः अस्मदादीनां कृते तु ढत्वादयः सन्ति एव खलु। नाम द्वित्वानन्तरम् अभ्यासस्य पूर्वखण्डत्वेन ति तस्य अभ्यास हलादिशेषं कृत्वा हि कोहोर्चु इत्यादिकं कृत्वा झि पुनः जि अभ्यासचर्चा नाम कुहोश्चुः अभ्यासचर्चा इत्यादिकं कृत्वा जि इति यथा लभ्येत तदर्थम् अत्र असिद्धत्वविचारः। पूर्वत्रासिद्धीयम् अद्वित्वे इत्येतस्य च अनित्यत्वम् उच्यते, एवं खलु। अतः औजि ढत् इति रूपं तेषां मते भवति। अस्मिन् पक्षे रूपाणि वदामः। औजिढत्, औजिढताम्, औजिढन्, औजिढः, औजिढतम्, औजिढत, औजिढम्, औजिढाव, औजिढाम। आत्मनेपदपक्षे औजिढता, औजिढेताम्, औजिढन्त, औजिढथाः, औजिढेथाम्, औजिढध्वम्, औजिढे, औजिढावहि, औजिढामहि। सम्यक्। इदानीम् अत्र मतान्तरं वर्तते। अग्रे ढिशब्दस्येति मूले पश्यन्तु। ढिशब्दस्य द्वित्वम् इत्यन्ये एवं खलु। ढिशब्दस्य द्वित्वं भवति इति केचन अन्ये कथयन्ति। औडिढत् कथितव्याकरणं पूर्वत्रासिद्धीयमद्वित्वे इत्यस्य क्वचित् अनित्यत्वेपि अत्र तद् अप्रवृत्तौ मानाभावात् इति भावः। नाम तस्य अत्र प्रवृत्तिः न भवति इत्यत्र मानम् अथवा प्रकृते अप्रवृत्त्यर्थं किमपि ज्ञापकं प्रमाणं वा अपेक्षितं खलु, तन्नास्ति इति कृत्वा ढि इत्येतस्य एव द्वित्वं भवति। तेषां मते तु औडिढत् अभ्यासस्य जष्ट्वेन डकारः लभ्यते तावदेव। अतः तेषां मते औडिढत्, औडिढताम्, औडिढन्, औडिढः, औडिढतम्, औडिढत, औडिढम्, औडिढाव, औडिढाम इमानि रूपाणि तत्र भवन्ति। समीचीनं। ततः आम् लृङ्लकारः अवशिष्यते खलु। लुङि तु विशेषः आसीत्, स च विशेषः दृष्टः एव। लृङ्लकारे परस्मैपदपक्षे औढयिष्यत्, औढयिष्यताम्, औढयिष्यन्, औढयिष्यः, औढयिष्यतम्, औढयिष्यत, औढयिष्या, औढयिष्यम्, औढयिष्याव, औढयिष्याम। आत्मनेपदपक्षे औढयिष्यत, औढयिष्येताम्, औढयिष्यन्त, औढयिष्यथाः, औढयिष्येथाम्, औढयिष्यध्वम्, औढयिष्ये, औढयिष्यावहि, औढयिष्यामहि इमानि रूपाणि भवन्ति। अग्रे किमुच्यते तदपि पश्यामः। अग्रे ऊढमाख्यत्, पूर्वं तु ऊढिमाख्यत् इति उक्तम्। इदानीम् ऊढमाख्यत्, अत्रापि लुङि एव विशेषं कथयन् अस्ति। ऊढमाख्यत् इत्येतस्मिन् अर्थे अत्रापि यः
ण्यन्तः धातुः वर्तते सः ऊढि इत्येव भविष्यति न वा? अतः तत्र ऊढयति ऊढयते इति लटि पूर्वदेवरूपाणि पुनः वक्तव्यानि इति न सन्ति। ऊढयाञ्चकार इत्यादीनि ऊढयाञ्चक्रे ऊढयाञ्चक्रे इत्यादीनि लिटिरूपाणि पूर्वदेव सन्ति, पुनः वक्तव्यानि इति नास्ति। पुनः लिटि ऊढयिता ऊढयितासे इत्यादीनि रूपाणि ऊढयितासि ऊढयितासे इत्यादीनि रूपाणि पूर्वदेव भविष्यन्ति। लुटि दृटि अपि ऊढयिष्यति ऊढयिष्यते पूर्वदेव भविष्यन्ति। लोटि अपि ऊढयतु ऊढयतां पूर्वदेव रूपाणि भविष्यन्ति। ततः लङि अपि औढयत् औढयत इत्यपि पूर्वदेव भविष्यन्ति। लिङि ऊढयेत् ऊढयेत इत्यपि पूर्वदेव भविष्यन्ति। आशीर्लिङि ऊढ्यात् ऊढयिशिष्ट इति इमानि अपि रूपाणि पूर्वदेव भविष्यन्ति। लुङि विशेषः अस्ति, अतः लुङः विषये अत्र अधुना कथयन्नस्ति ग्रन्थकारः। उक्तमेव खलु औजढत् औजढत् औडढत् नाम यथा अधुनैव अस्माभिः सिद्धान्तः पूर्वत्रासिद्धीयमद्वित्वे इत्यस्य अनित्यत्वं प्रतिपाद्य द्विविधानि रूपाणि यानि अधुनैव साधितानि तद्वद्रूपाणि अत्रापि अवगन्तव्यानि इति भावः। अत्रापि एषः वः धातुमेव स्वीकुर्वन्नस्ति, तस्य सम्प्रसारणव्यवस्था अपि ज्ञेया। अथवा ऊहवितर्केति धातोः क्तान्तः अपि ऊढ इति शब्दः सिद्धः भवति। सम्यक् वः धातोः अपि भवत्येव। कथयति वः धातोः क्तप्रत्यये ढत्वधत्वष्टुत्वढरोपेषु ऊढशब्दात् ण्यन्तात् चङि, एवं खलु? ण्यन्तात् लुङि चङि। ढत्वादिनाम् असिद्धत्वात् हते इत्यस्य नाम हत इत्येतस्य द्वित्वे हरादिशेषे अभ्यासस्य च्युत्वे रूपं किम्? औजढत् पूर्वमेव। तर्हि परस्मैपदपक्षे वदामः रूपाणि हत इत्येतस्यैव द्वित्वपक्षे। औजढत् औजढताम् औजढन् औजढः औजढतम् औजढत औजढम् औजढाव औजढाम आत्मनेपदपक्षे। औजढत औजढेताम् औजढन्त औजढथाः औजढेथाम् औजढध्वम् औजढे औजढावहि औजढामहि। इमानि अत्र भवन्ति रूपाणि। ततः औडढत् नाम ढ इत्येतस्यैव द्वित्वम् इति पक्षे तत् कथयति। औडढत् इति कथयति पूर्वत्रासिद्धीयमद्वित्वे इति ढत्वादीनाम् असिद्धत्वाभावपक्षे ढशब्दस्य द्वित्वरूपेण द्वित्वे रूपं। सम्यक्। अतः औडढत् इति भवति। रूपाणि वदामः। औडढत् औडढताम् औडढन् औडढः औडढतम् औडढत औडढम् औडढाव औडढाम। समीचीनम्। आत्मनेपदपक्षे औडढत औडढेताम् औडढन्त औडढथाः औडढेथाम् औडढध्वम् औडढे औडढावहि औडढामहि। समीचीनम्। इति इमानि अत्र रूपाणि भवन्ति। अग्रे कथयति। अग्रे कश्चन विचारः अत्र वर्तते। नन्विह परत्वात् टिलोपे सति क्व तत्र औडढत् इत्यादिषु कथयति। परत्वात् टिलोपे सति णिच् सहितस्य हतीति ढीत्यस्य वा द्वित्वे नाम हति इति पक्षे वा ढी इति पक्षे वा द्वित्वे कृते अभ्यासे इकारः एव श्रूयेत नत्वकारः इत्यतः आह। नैव औजढत् औडढत् इति उच्यमानमस्ति खलु। पूर्वं तु औजिढत् औडिढत् इति साधितम्। तर्हि प्रकृते हतीत्यस्य ढीत्यस्य कुतः उच्यते? हतेत्यस्य ढेत्यस्य इति वा वक्तव्यम्। रूपं तु उभयत्र समानं नाम ऊढि इति शब्दस्तु उभयत्रापि समानः अस्ति खलु।
अतः प्रक्रियायां क्व भेदः आयातः? अयं भेदः क्तिनः क्तप्रत्ययस्य च कारणात् अस्ति। सम्यक्। तर्हि वस्तुतः प्रकृते तु ढ इत्येतस्य द्वित्वप्रसङ्गः वर्तते खलु। हत इत्येतस्य द्वित्वप्रसङ्गः वर्तते। अतः व्याख्यात्रा एतद् उभयत्रापि उच्यमानमस्ति वा इति भाति। नाम औजिढत् इत्यत्रापि औजिढत् औडिढत् इत्यत्रापि औजढत् औडढत् इत्यत्रापि पश्यामः किं कथयति अग्रे। यत् ननु परत्वात् टिलोपे सति णिच्सहितस्य हति इत्येतस्य ढि इत्यस्य वा द्वित्वे कृते अभ्यासे इकारः एव श्रूयेत। तर्हि अभ्यासे इकारचर्चा यदि जायमाना अस्ति तर्हि तु औजढत् औडढत् इत्यत्र एव एषः अयं विषयः उच्यमानः वर्तते। एवं खलु कथयति। न तु अकारः, नाम अकारः न श्रूयेत इत्यतः आह ओः पुयण् इत्यादि। मूले पश्यन्तु तत्र ओः पुयण् जपरे इति वर्गप्रत्याहारजग्रहः लिङ्गं द्वित्वे कार्येणावच आदेशो न इति ऊनयता उक्तम्। एतत् पूर्वं पठितमस्ति अस्माभिः। द्वित्वे कार्ये णिच्च च आदेशो न भवति इति। आदौ द्वित्वमेव भवति। द्वित्वे कार्ये णिचि अचः आदेशः न भवति इति। तदेव आदौ द्वित्वमेव भवति इति उच्यते। एवं खलु। अयञ्च सिद्धान्तः अस्माभिः पूर्वं विस्तरेण पठितः वर्तते। एवं खलु। अतः प्रकृते नाम परत्वात् टिलोपे सति इति यदुक्तं तद् परत्वात् टिलोपे सति णिच् सहितस्य हति इति ढि इति वा द्वित्वे कृते। एवं खलु। तदेव हति अथवा ढि इत्येतस्य द्वित्वं न भवति। नाम परत्वात् टिलोपः आदौ न भवति इति भावः। अतः परत्वात् आदौ णिचि परतः द्वित्वमेव भवति इति भावः। चङ्परेणौ आदौ तत्र द्वित्वमेव भवति इति भावः। अतः एव प्रकृते ह इत्येतस्य तत्र नैव क्तान्तत्वेन लब्धः या ऊढ ढ हत इत्येतस्य ढादिनाम् असिद्धत्वात् हत इत्येतस्य एव द्वित्वं भवति इति भावः। सम्यक्। एतत् सर्वं नाम वर्गप्रत्याहारजग्रहः कथं लिङ्गं भवति इति सर्वं पूर्वं विस्तरेण अस्माभिः ऊनयतु नाम ऊनयति इति रूपपठनवेलायां विस्तरेण साधितं वर्तते। नाम णिच्च च आदेशो न भवति। नाम अत्र प्रकृते टिलोपादेशः आदौ न भवति परन्तु तत्र द्वित्वमेव आदौ भवति इति अयं सिद्धान्तः पूर्वं विस्तरेण पठितः वर्तते। णिच्च च आदेशो न भवति द्वित्वे कार्ये इति पठितमस्ति खलु। तदेव अत्र अस्ति, अन्यत् किमपि नास्ति इति लुङि कश्चन विशेषः। ततः अग्रे पश्यामः। लृङ्लकारः भवति तस्य परस्मैपदपक्षे रूपाणि कथयामः। औढयिष्यत् औढयिष्यताम् औढयिष्यन् औढयिष्यः औढयिष्यतम् औढयिष्यत औढयिष्यम् औढयिष्याव औढयिष्याम आत्मनेपदपक्षे औढयिष्यत औढयिष्येताम् औढयिष्यन्त औढयिष्यथाः औढयिष्येथाम् औढयिष्यध्वम् औढयिष्ये औढयिष्यावहि औढयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे इतोपि विशेषाः सन्ति। अन्यानि अन्यविधनामधातून् आदाय विशेषाः वक्ष्यन्ते। अद्यतनपाठः तु तावत् अस्माभिः अत्रैव उपसंहृतिं नीयते। णावच्च च आदेशः न भवन्ति णिच्च च आदेशः न भवन्ति इति विशिष्टः सिद्धान्तः यः पूर्वं पठितः सः व्याख्यात्रा स्मारितः इति तु विशेषः प्रवृत्तः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन् तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथिता स्तुर्यपञ्चमाध्यायवर्तिनः
प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते नामधातुप्रकरणस्यास्य अस्माकं क्रमे एषः 20तमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।